ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं देवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्रापुर्युर्मानवाः शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चार्चर्य नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। रम्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद् भक्त्या पुण्डरीकाक्षं स्तवेश्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मः परमं यः परायणम्। पवित्राणां पवित्रं यो मंगलानां च मंगलं देवतं देवतानां च भूतानां यो अव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूते। ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभुः भूतकृत भूत भद्भावो भूतात्मा भूत भावनः। भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुभूतादिर्निधिरव्ययः। संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभूः शंभुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभुः। विश्वकर्मा मनुत्वष्टा स्तविष्ट स्तविरो ध्रुवः अग्राह्यः शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः। प्रभूतस्त्रीकाकुब्धां पवित्रं मंगलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्मं विश्वरेता प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वैश्वरः सिद्धः सिद्धि सर्वादिरच्युतः। वृषा कपिरे मे आत्मां सर्वयोग विनिश्रितः। वसुर्वसुमनाः सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहिशिरा बभ्रुर्विश्वयोनि शुचिश्रवः। आम्रतः शाश्वत स्थाणुर्वरारोहो महातपः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेद वेद व्यंगो वेदांगो वेद वित्कविः। लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः। चतुरात्मां चतुर्व्यूह चतुर्दृष्ट चतुर्भुजः। भ्राजरिष्णु भोजनं भोक्ता सष्णुर्जगदादिजः। अनगो विजयो जेता विश्वयोनि पुनर्वसुः। उपेन्द्रो वामनः प्रासुरं मोघः शुचेरुर्जितः। अतीन्द्र संग्रह सर्गो धृतात्मान्यमो यमः। वेद्यो वेद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् मे आत्मा महाद्रिधिक।
महिषवासो महीभर्ता श्रीनिवास सतांगति अनिरुद्ध सुरानंदो गोविंदो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः आमृत्यु सर्वदृक् सिंह संधाता संधिमास्तिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो अनिमिष सृग्वी वाचस्पतिरुदारतिः अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः सस्मूर्धा विश्वात्मा सस्राक्ष सस्पात् आवर्तनो निर्वतात्मा संवर्त संप्रमर्दनः असंवर्तको वहिरनीलो धरणीधरः सुप्रसादः प्रश्नात्मा विश्वधृग विश्वभुग्व्य बभुः सत्कृता सत्कृत साधुर्जन्हु नारायणो नरः असंख्ययो अप्रमेयात्मा विशिष्ट शिष्टकृचोच्चिः सिद्धार्थ सिद्ध संकल्पः सिद्धिदः सिद्धि साधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नेकरूपो बृहद्रूपः शिपिविष्ट प्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः वृद्ध स्पष्टाक्षरो मंत्रचंद्रा सुभास्कर द्युतिः अमृता सूद्भवो भानुः शशिबिंदु सुरेश्वरः औषधं जगत सेतु सत्यधर्म पराक्रमः भूत भव्य भवन्नाथ पवन पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभु युगादिकृतद्योगावृतो नेकमायो महासनः अदृश्यो अव्यक्त रूपश्च ससजिदानन्तजित इष्टो अवेशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानं प्रमतः प्रतिष्ठितः स्कंद स्कंधरो धुर्यो वरदो वायुवाहनः वासुदेवो ब्रह्मानुरादिदेव पुरंदरः अशोकस्तारणस्तारः शूरः स्वरीर्जनैश्वरः अनुकूल सताव्रतः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भ शरीरभृतः महर्षिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः उद्भव क्षोभणो देवः श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परर्धि परम स्पष्ट तुष्ट पुष्ट सुवेक्षणः रामो विरामो बिरजो मार्गो नेयो नयो अनयः वीर शक्तिमतां श्रेष्ठो धर्मो धर्म विद्युत्तमः वैकुंठ पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरथोच्छदः ऋतु सुदर्शनः कालः परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावर स्थाणुः प्रमाणं बीजमव्यम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्वीणः शतविष्टो अभूर्धर्म यूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षम क्षाम समीहनः यज इज्जो महेज्यश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्म सुघोषः सुहृदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वसो व्यापी नेकात्मां नेकर्म कृतः वत्सलो वत्सलो वत्से रत्नगर्भो धनैश्वरः धर्मगुप्त धर्मी सदा सत्क्षरम् अविज्ञाता सस्रांसुर्विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृतगुरुः उत्तरो गोपितरे गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत भृद्भोक्ता कपीन्द्रो भूरदक्षिणः सोमपो अमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वताङ्पतिः जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वभाव्यो जितामित्र प्रमोदनः आनंदो नंदनो नंद सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदस्त्रेदशाध्यक्षो महाश्रृंगः कृतान्तकृतौ
महावराहो गोविंदः सुषेणः कनकांगदी व्यूहो गभीरो गहनो गुप्तचक्र गदाधरः वेदा स्वांगो अजितः कृष्णो दृढ़ संकर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महात्मनः भगवान् भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सशृणुन् गति सत्तमः सुधन्वा खंड परशुर्दारुणो द्रविण प्रदः दिवि स्प्रक सर्वव्यासो वाचस्पतिरयो निजः त्रिशमा सामगः सामं निर्वाणं भीष्णं भिषकः संन्यास कृच्छमः शांतो निष्ठा शांतिपरायणं शुभांग शांतिदः शिष्टा कुमुदकुलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निर्वतात्मा संक्षेत्मा क्षेमकृचिच्छ्वः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांबरः श्रीदः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रियाश्रियः स्वच्छ स्वंगः सतानंदो नंदिर्ज्योति गणेश्वरः विजितात्मा विधेयात्मा सकृतिश्चिन्न संशयः उदीर्ण सर्वतोरनीशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिष्यमान चित्तः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रत्युम्रो अमित विक्रमः कालनेमिनिः वीरः शौरी सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिः हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनंतो धनंजयः ब्रह्मणो ब्रह्मकृत ब्रह्म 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 विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्य स्तव प्रियः स्तोत्रम स्तुति स्तोतारण प्रियः पूर्ण पूरिता पुण्यम पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो द्रप्तो दुर्धरो अथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेक मूर्तिरव्यक्तः शतमूर्ति शताननः एकोनेकः सवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांग चंदनांगदी वीरः विस्मः शून्यो धृताश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो वर्षो द्युतिधरः सर्वशस्त्रभृतांबरः प्रगहो निग्रहो व्यग्रो नेकशृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात समावर्तो निर्वतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंग सुतंतु स्तंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्नाभ सुलोचनः अर्को वाजसन संगी जयंत सर्वविजयी सुवर्ण बिंदु रक्षोभ्यः सर्वभागी ईश्वरेश्वरः महाहृदो महाग्रतो महाभूतो महानिधि कुमुदः कुंदरः कुंद प्रजन्यः पावनो अनिलः अमृतासो अमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरो अश्वत्थश्चाणुरान्ध्रनिषूदनः सहस्रार्ची सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तिर्नघो अचिन्त्यो भयकृत् भयनाशनः अनुबृहत्कृशः स्थूलो गुणभ्रन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राङ्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामतः आश्रमाश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजित सरसहो नियतां नियमो यमः सत्त्वान् सात्विक सत्य सत्यधर्मपरायणः अभिप्रायः प्रियार्हो हरः प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचेर्हुतभुग्ये वभुः
रविर्विरोचन सूर्य सविता रविलोचनः अनंतो हुत भुग्भोक्ता सुगदो नेकजो अग्रजः अनिर्विणः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातं तमः कपिलः कपिराप्ययः स्वस्ति स्वस्ति कृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जित शासनः शब्दातिगः शब्दशः शिशिरः सर्वरीक्रः अक्रूरः पेशलो दक्षो दक्षिणः शमिणाम्बरः विद्यत्तमो बीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्वप्रनाशनः वीरः रक्षणं सन्तो जीवनं पर्यवस्थितः अन्तरूपो अनन्त श्रीर्जित मन्योर्भयापः चतुरस्तो गभीरात्मां विदिशो व्यादिशो दिशः अनादिभूर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्मादिर्भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पः स प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्राणः प्रमाणं प्राणनिलयः प्राणभृति प्राणजीवनः तत्त्वं तद्विदेकात्मां जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृतज्ञे यज्ञभुग्यज्ञ साधनः यज्ञान्तकृत यज्ञगृहमन्नमन्नात् एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दन स्रष्टा क्षितिशः पापनाशनः संघभृन्नन्दकी चक्रे सांगधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः इतीदं कीर्तनीयश्च केशवस्य महात्मनः नाम्नां सहस्रदिव्यानां शेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यच्चापरिकीर्तेत् नाशुभं प्राप्नुयात् किञ्चितो अमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्र सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी चाधर्माप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् सदोत्थाय शुचिदस्तगत्मानसः सहस्रं वासुदेवस्य नाम्नामेत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां सेमाप्नोति श्रेयं प्राप्नोत्यनुमात्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवति रोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत् बन्धनात् भयान् मुच्येत् भीतस्तु मुच्येतापन् आपदः दुर्गाण्यति तरस्त्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मृत्यो वासुदेव परायणः सर्वपाप विशुद्धात्मां याति ब्रह्म सनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवम् अधियानः श्रद्धा भक्ति समन्वितः युज्येतात्म सुख शांति श्रीधृते स्मृति कीर्तिभिः न क्रोधो न च मात्सर्य न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमै द्यो सचन्द्रार्क नक्षत्रा खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयछोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इंद्रियाणि मनोबुद्धि सत्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमः परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमः जंगम चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च वेदा शास्त्राणि विज्ञान मे तत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुवाप्यं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्
ओम तत्सदिति श्री महाभारते शतशास्त्र्यां संहितायां वैयासिक्यामानुशासनिके पर्वणि श्री भीष्म युद्ध संवादे श्री विष्णुर्दिव्यसहस्रनाम स्तोत्रम। हरि ओम तत्सत, हरि ओम तत्सत, हरि ओम तत्सत।